ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्। ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि तन्नः स्कन्दः प्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि तन्नः शेषः प्रचोदयात्। ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्। ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि तन्नः स्कन्दः प्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि तन्नः शेषः प्रचोदयात्। ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्। ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि तन्नः स्कन्दः प्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि तन्नः शेषः प्रचोदयात्। ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्। ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि तन्नः स्कन्दः प्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि तन्नः शेषः प्रचोदयात्। ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्। ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि तन्नः स्कन्दः प्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि तन्नः शेषः प्रचोदयात्। ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्। ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि तन्नः स्कन्दः प्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि तन्नः शेषः प्रचोदयात्। ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्। ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि तन्नः स्कन्दः प्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि तन्नः शेषः प्रचोदयात्। ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्। ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि
तन्नः स्कन्दप्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि तन्नः शेषः प्रचोदयात्। ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्। ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि तन्नः स्कन्दः प्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि तन्नः शेषः प्रचोदयात्। ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्। ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि तन्नः स्कन्दः प्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि तन्नः शेषः प्रचोदयात्। ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्। ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि तन्नः स्कन्दः प्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि तन्नः शेषः प्रचोदयात्। ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्। ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि तन्नः स्कन्दः प्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि तन्नः शेषः प्रचोदयात्। ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्। ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि तन्नः स्कन्दः प्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि तन्नः शेषः प्रचोदयात्। ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्। ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि तन्नः स्कन्दः प्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि तन्नः शेषः प्रचोदयात्। ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्। ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि तन्नः स्कन्दः प्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि तन्नः शेषः प्रचोदयात्। ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्।
ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्। ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि तन्नः स्कन्दः प्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि तन्नः शेषः प्रचोदयात्। ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्। ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि तन्नः स्कन्दः प्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि तन्नः शेषः प्रचोदयात्। ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्। ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि तन्नः स्कन्दः प्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि तन्नः शेषः प्रचोदयात्। ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्। ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि तन्नः स्कन्दः प्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि तन्नः शेषः प्रचोदयात्। ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्। ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि तन्नः स्कन्दः प्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि तन्नः शेषः प्रचोदयात्। ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्। ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि तन्नः स्कन्दः प्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि तन्नः शेषः प्रचोदयात्। ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्। ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि तन्नः स्कन्दः प्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि तन्नः शेषः प्रचोदयात्। ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्। ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि तन्नः स्कन्दः प्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि
तन्नः शेषः प्रचोदयात्। ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्। ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि तन्नः स्कन्दः प्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि तन्नः शेषः प्रचोदयात्। ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्। ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि तन्नः स्कन्दः प्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि तन्नः शेषः प्रचोदयात्। ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्। ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि तन्नः स्कन्दः प्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि तन्नः शेषः प्रचोदयात्। ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्। ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि तन्नः स्कन्दः प्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि तन्नः शेषः प्रचोदयात्। ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्। ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि तन्नः स्कन्दः प्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि तन्नः शेषः प्रचोदयात्। ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्। ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि तन्नः स्कन्दः प्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि तन्नः शेषः प्रचोदयात्। ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्। ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि तन्नः स्कन्दः प्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि तन्नः शेषः प्रचोदयात्। ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्।
ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि तन्नः स्कन्दः प्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि तन्नः शेषः प्रचोदयात्। ॐ भुजङ्गाय विद्महे चक्षुश्रवाय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ कद्रिपुत्राय विद्महे नागराजाय धीमहि तन्नो अनन्तः प्रचोदयात्। ॐ कार्तिकेयाय विद्महे शक्तिहस्ताय धीमहि तन्नः स्कन्दः प्रचोदयात्। ॐ सर्पराजाय विद्महे महानागाय धीमहि तन्नः शेषः प्रचोदयात्।